ईपीजी पाठशालायां भवतां समेषां हार्दं स्वागतम्। अहं डॉक्टर दयालसिंहः श्रीलालबहादुरशास्त्री राष्ट्रीयसंस्कृतविद्यापीठतः तस्य व्याकरणविभागस्य प्राध्यापकः। प्रथमः अयं पाठः। भारतीयसंस्कृतव्याकरणपरम्परा वर्तते अत्यन्तमेव विशाला समृद्धा च। अस्यां परम्परायाम् अनादिकालादेव नैके व्याकरणसम्प्रदायाः पुष्पिताः पल्लविताः अभूवन्। यथा ऐन्द्रसम्प्रदायः, पाणिनिसम्प्रदायः, चान्द्रसम्प्रदायः, कातन्त्रसम्प्रदायः, वोपदेवसम्प्रदायः, सारस्वतसम्प्रदायः, शाकटायनसम्प्रदायः, हैमसम्प्रदायश्चेत्यादयः। एतेषु नानाविधेषु सम्प्रदायेषु नैके सम्प्रदायाः जैनबौद्धादिभिराचार्यैः प्रवर्तिताः। तेषां ये सम्प्रदायाः आसन् तेषु सम्प्रदायेषु बहवः सम्प्रदायाः सम्प्रति लुप्ताः जाताः, केचन अद्यापि अवशिष्यन्ते। यद्यपि अद्यत्वे आर्षं पाणिनीयं व्याकरणं सर्वाधिकं प्रतिष्ठिततमं वर्तते, तथापि तदितराणि व्याकरणानि आधुनिके कालेपि स्वकीयं वैशिष्ट्यं धारयन्तः शब्दशास्त्रस्य गौरवं संवर्धयन्ति। येषु व्याकरणेषु चान्द्रव्याकरणम् अतितरां महत्वाधायी वर्तते। अस्मिन् पाठे तस्यैव व्याकरणस्य तस्य कर्तुः च परिचयः अस्माभिः प्रस्तूयते। वस्तुतः प्राचीनसंस्कृतवाङ्मयप्रणेतॄणां विषये इदं सविशेषम् उल्लेखनीयं यत् तैः स्वकीयजीवनविषये मौनमेवावलम्बितम्। यद्यपि तेषां कर्तृत्वमेव तेषां माहात्म्यं गौरवं च प्रतिपादयति, तथापि ऐतिहासिकदृष्ट्या अस्माकं महती हानिर्जाता। अस्मिन् प्रसङ्गे अस्यापि महावैयाकरणस्य जीवनवृत्तविषये न कापि स्पष्टा सूचना कुतश्चित् प्राप्यते। आचार्येण चन्द्रगोमिना एकतः नूतनं व्याकरणं प्रणीय अस्माकं शास्त्रीया परम्परा उत्कर्षं नीता, अपरतः काव्यनाटकानि प्रणीय अपि साहित्यसंवर्धनं कृतम्। एवं सत्यपि लघुविस्पष्टसम्पूर्णव्याकरणप्रवर्तनेन तस्य प्रसिद्धिः व्याकरणप्रणेतृत्वेनैव जाता। चन्द्रगोमे वंशादिविषये यद्यपि प्रामाणिकी सूचना न प्राप्यते, तथापि कैश्चित् स्रोतोभिः इदं ज्ञायते यत् असौ काव्यालङ्कारस्य कर्तुः भामहस्य पितुः श्रीरकृतगोमिनः वंशे जातः। चन्द्राचार्यस्य विविधैः उल्लेखैः इदं स्पष्टतया प्रतीयते यत् असौ बौद्धमतावलम्बी आसीत्। यथा चान्द्रवर्णसूत्रारम्भे नमो मञ्जुघोषाय नमो मारजिते इति बुद्धमेव स्मारयति, तथैव विविधपाठारम्भे मङ्गलश्लोकेषु बुद्धस्मरणमेव आचार्येण विधीयते। यथा चान्द्रसूत्रवृत्तौ रुद्रो विश्वेश्वरो देवो युष्माकं कुलदेवता मारजित् सुगतो बुद्धः अस्माकं कुलदेवता। एवं विधानि अन्तःसाक्ष्याणि तदीये व्याकरणसाहित्ये प्राप्यन्ते, येन स्पष्टं भवति यदयं बौद्धमतावलम्बी आसीत्। इदमपि ज्ञायते यत् बौद्धमतस्य हीनयानसम्प्रदायस्य योगाचारशाखायाः आचार्यः स्थिरमतिः अस्य गुरुः आसीत्। अस्य मूलनिवासविषयेपि भूयांसः मतभेदाः वर्तन्ते। आचार्येण चन्द्रगोमिना स्वकीयमूलस्थानविषये सङ्केतः प्रायशः यः दत्तः तैः विद्वद्भिः अनुमानं क्रियते। यथा उणादिसूत्रविषये ये पवर्गीयवर्णाः वर्तन्ते तेषां तत्र बकारशब्दसिद्धिप्रसङ्गे वकारान्तशब्दानामपि पाठः दृश्यते। युधिष्ठिरमीमांसकमतानुसारेण एष उच्चारणदोषः प्रायः बङ्गवासिषु प्राचीनकालादेव दृश्यते। बङ्गप्रदेशे च व्याकरणमिदं प्रसिद्धिं गतं, तस्मात् इदम् अनुमातुं शक्यते यत् बङ्गप्रदेशीयः असौ आसीत्। वस्तुतः ववयोरभेदः इति कृत्वा प्राचीनकालात् अद्यापि बहवो विद्वांसः बकारवकारयोः तुल्यमेवोच्चारणं कुर्वन्ति। राजतरङ्गिण्याः कर्तुः कल्हणस्योल्लेखानुसारेण काश्मीराधिपतेः अभिमन्योः आज्ञया चन्द्राचार्यः परिभ्रष्टस्य लुप्तपठनपाठनस्य व्याकरणमहाभाष्यस्य पातञ्जलस्य प्रचारं कृतवान्। तत्र स आह चन्द्राचार्यादिभिर्लब्ध्वा देशं तस्मात् तदागमं प्रवर्तितं महाभाष्यं स्वं च व्याकरणं कृतम्।
आचार्येण चन्द्रगोमिना चान्द्रवृत्तौ विविधस्थलेषु काश्मीरप्रदेशस्य भावपूर्णं स्मरणं कृतं यथा स्मरसि देवदत्त काश्मीरेषु वत्स्यामः। एभिः उल्लेखैः अनुमातुं शक्यते यत् तस्य मूलस्थानं काश्मीरप्रदेशः स्यात् अथवा काश्मीरप्रदेशेन सह तदीयः आसीत् कश्चन घनिष्ठः सम्बन्धः। तथैव स्थितिकालविषयेऽपि मतभेदाः प्राप्यन्ते। विद्वांसः ख्रीष्टपूर्वपञ्चमशताब्द्याः प्रभृति ख्रीष्टस्य पञ्चमशताब्दीपर्यन्तं विविधेषु चरणेषु तस्य स्थितिकालं साधयन्ति। परं डॉक्टर हर्षनाथ मिश्र महोदयाः विविधतर्कपुरस्सरं साधयन्ति यत् ख्रीष्टस्य पञ्चमशताब्द्यामेव तस्य स्थितिकालः स्वीकरणीयः। कृतित्वविषये वक्तुं शक्यते यद्यपि चन्द्राचार्यस्य ख्यातिः वैयाकरणत्वेन विद्यते तथापि व्याकरणातिरिक्तम् अन्येपि ग्रन्थाः तेन प्रणीताः। तन्नाम्ना प्रसिद्धेषु ग्रन्थेषु व्याकरणग्रन्थातिरिक्तम् अन्येपि ग्रन्थाः सन्ति। व्याकरणग्रन्थाः तु प्रसिद्धाः यथा चान्द्रव्याकरणं, चान्द्रवर्णसूत्राणि, चान्द्र उणादिसूत्राणि, चान्द्रपरिभाषासूत्राणि, चान्द्रधातुपाठः, लिङ्गानुशासनं, महाभाष्यस्य पुनरुद्धारः। इतः परम् अन्याः अपि तस्य कृतयः वर्तन्ते। शिष्यलेखः धर्मकाव्यं वर्तते, आर्यसाधनशतकं काव्यं वर्तते, आर्यतारान्तरवलिविधिः वर्तते, अपरं स्तुतिकाव्यं, लोकानन्दः वर्तते नाटकं। तथापि तस्य ख्यातिः वैयाकरणत्वेन वर्तते। चान्द्रव्याकरणस्य स्वरूपविषयेपि वक्तुं शक्यते। यद्यपि साम्प्रतम् आचार्येण चन्द्रगोमिना प्रणीते व्याकरणे 6 अध्यायाः एव उपलभ्यन्ते तथापि युधिष्ठिरमीमांसक प्रभृतीनाम् आचार्याणां मतानुसारेण तेन 8 अध्यायात्मकं व्याकरणं प्रणीतम्। अध्यायद्वयं च तत्र कालात् क्वचित् विलुप्तं। स्वमतं पोषयितुं मीमांसकमहोदयेन स्वरविषयकाणि तदीयानि अनेकानि उद्धरणानि समुपस्थापितानि। अन्ये विद्वांसः मन्यन्ते यत् बौद्धमतावलम्बित्वात् तेन स्वरप्रकरणस्य वैदिकप्रकरणस्य च विवरणं न प्रस्तुतम्। एतदतिरिक्तं चन्द्राचार्येण व्याकरणस्य खिलपाठाः अपि समुपस्थापिताः। इदं सुस्पष्टमेव यत् इमे 6 अध्यायाः प्रत्येकं 4 पादेषु विभक्ताः। आदौ आचार्येण 13 प्रत्याहारसूत्राणि समुपनिबद्धानि। तत्र इदमुल्लेखनीयं यत् वर्णसमाम्नाये 14 सूत्राणि प्राप्यन्ते। तत्र आचार्येण चन्द्रेण हयवरट् लण् इत्यनयोः 2 सूत्रयोः स्थाने हयवर लण् इति एकमेव सूत्रम् उपन्यस्तं। तस्मात् तत्र 13 एव सूत्राणि विद्यन्ते। प्रथमाध्यायस्य प्रथमे पादे आदौ तेन उपयोगिनीनां संज्ञानां परिभाषाणाम् उल्लेखः कृतः। यद्यपि असंज्ञं इदं व्याकरणमुच्यते तथापि संज्ञाविहीनं व्याकरणं नैव भवितुमर्हति। तस्मात् काश्चन उपयोगिन्यः संज्ञाः तत्र उपन्यस्ताः। ततः परं सनाद्यन्तः प्रत्ययाः वर्णिताः। तदनु च अस्मिन्नेव पादे कृत्प्रकरणविषयकाणि सूत्राणि समुपनिबद्धानि। एवमेव द्वितीय-तृतीयपादयोः अपि प्रकरणमिदं प्रवर्तते। तत्र च लकारार्थप्रक्रिया अपि वर्तते। तृतीयपादान्ते शबादिविकरणविषयकाणि सूत्राणि वर्तन्ते। चतुर्थे पादे तिङ्प्रत्ययविषयकाणि सूत्राणि उपलभ्यन्ते। चतुर्थपादस्योत्तरे भागे परस्मैपदात्मने पदविषयकसूत्राणि उपन्यस्तानि। द्वितीयाध्यायस्य प्रथमपादारम्भे सुबन्तप्रकरणं तत्र समुपनिबद्धं। यानि तत्र सूत्राणि वर्तन्ते तत्र सुविषयकाणि वर्तन्ते। ततः परं कारकप्रकरणसम्बद्धानि सूत्राणि निर्दिष्टानि। द्वितीयपादे समासप्रकरणविषयकाणि सूत्राणि सङ्कलितानि। तृतीये पादे स्त्रीप्रत्ययप्रकरणविषयकाणि सूत्राणि समुपनिबद्धानि। द्वितीयाध्यायस्य चतुर्थपादादारभ्य चतुर्थाध्यायपर्यन्तं तद्धितविषयकाणि सूत्राणि समुपनिबद्धानि। पञ्चमाध्यायस्य प्रथमे पादे आदौ प्रत्यये परे धातोर्जायमानाः द्वित्वसम्प्रसारणादि विकाराः प्रदर्शिताः। तदुत्तरे भागे संहितासूत्राणि समुपस्थापितानि। द्वितीये पादे आदौ अलुप्रकरणं समुपस्थापितं। ततः परं समासे कृते प्रातिपदिकेषु जायमानाः विकाराः प्रदर्शिताः। प्रत्ययेषु परेषु तथैव तृतीये पादेपि धातुषु प्रातिपदिकेषु जायमानाः विकाराः सूत्रिताः। तदनु तत्रैव
प्रत्ययादेश संबद्धानि सूत्राण्यपि समुपनिबद्धानि। चतुर्थे पादे प्रत्यये विकारैः सह आगमानाम् उल्लेखः अपि कृतः। षष्ठाध्यायस्य प्रथमे पादे प्रायः कृत्प्रत्ययेषु धात्वादेशाः तद्धितेषु परेषु प्रातिपदिकेषु जायमानाः विकाराः सूत्रिताः। द्वितीये पादे आरम्भे धातुविकाराः सुपि परे प्रातिपदिकविकाराः सङ्कलिताः। तृतीये पादे आदौ वीप्सादिषु द्वित्वं सूत्रितं। तदनु च धातुप्रातिपदिकादेशाः निपातनसिद्धानि रूपाणि च निरूपितानि। चतुर्थे पादे प्रायः षत्वणत्वविषयकानि सूत्राणि आचार्येण समुपनिबद्धानि। खिलपाठः भवति व्याकरणस्य महत्त्वपूर्णः भागः। लघु विस्पष्ट सम्पूर्णम् इति प्रतिज्ञा आदावेव चन्द्राचार्येण प्रकाशिता। तदनुसारेणैव स्वकीयस्य व्याकरणस्य सम्पूर्णत्वं प्रतिपादयितुं तेन स्वयमेव व्याकरणस्य खिलपाठानां प्रवचनमपि कृतम्। इह संक्षेपेण तेषां विषये चर्चा आवश्यकी। प्रथमं धातुपाठो भवति दधाति विविधानि शब्दरूपाणि इति धातुस्तत्राचार्येण चन्द्रगोमिना धा धातोः तुन् प्रत्ययेन धातुरिति शब्दः निष्पादितः। केषाञ्चित् विदुषां मतानुसारेण चन्द्राचार्येण धातुपाठप्रणयने कार्षकृत्स्नस्य आचार्यस्य अनुकरणं कृतं। परम् अन्ये विद्वांसो मन्यन्ते यत् अमुना अस्मिन् विषये पाणिनिरेव अनुकृतः। उल्लेखनीयं यत् कार्षकृत्स्नेन आचार्येण अदादिगणे एव जुहोत्यादिगणस्य समावेशः कृतः। तेन धातवः नवगणेषु एव विभाजिताः। परं चन्द्राचार्येण पाणिनिम् अनुसृत्य 10 गणेषु एव धातूनां विभाजनं कृतं। पूर्वाचार्याणां सामग्रीपरवर्तिनां कृते भवति महत्त्वाधायिनी तस्याः सामग्र्याः आचार्येण प्रभूतः प्रयोगः कृतः। वस्तुतः कस्यापि व्याकरणप्रणेतुः कृते धातुपाठप्रवचनम् अत्यन्तमेव महत्त्वपूर्णं भवति। धातुषु जायमानानां समानविकाराणाम् अवलोकनं सूत्रकारेण क्रियते। तत्रापि धातूनां क्रमः अत्यन्तमेव महत्त्वपूर्णो भवति। क्वचित् विकारसाम्यात् असौ गणमध्येपि अन्तर्गणं विदधाति। प्रत्येकं गणे धातुसङ्ख्या सूत्रसङ्ख्या च इह प्रस्तोतुं शक्यते। यथा तत्र भ्वादिगणः महत्तमो गणो वर्तते। अत्र इदं महत्त्वपूर्णं तथ्यं यत् पाणिनिमनुसृत्य यथा पाणिनिना भूवादयो धातवः इति सूत्रः कृतः तदनुसारेण प्रथमगणः भूवादिगणः इति उल्लिखितः। तत्र भूवादिगणे आचार्येण भूयांसः येषां धातूनां तत्र पाठः कृतः तेषां संख्या वर्तते 2,40,उत्तरसहस्रतमाः धातवः तेन तस्मिन् गणे विनिवेशिताः। ततः परम् अदादिगणे 8षष्टिसङ्ख्याकाः धातवः सन्ति। ततः परं तृतीयः गणः वर्तते जुहोत्यादिगणः। तत्र आचार्येण 23संख्याकाः धातवः समुपनिबद्धाः। तथैव दिवादिगणे 36,100 धातवः सन्ति। अग्रिमे पञ्चमे स्वादिगणे आचार्येण 30 धातवः परिगणिताः। ततः परं तुदादिगणे 41,100 धातवः परिकीर्तिताः। ततः परं रुधादिगणे 24 धातवः सन्ति। ततः परं तनादिगणो वर्तते। तनादिगणे केवलं 9 धातवः एव वर्तन्ते। अयं लघुतमो गणः। ततः क्रियादिगणः वर्तते। क्रियादिगणे 53 धातवः भवन्ति। अन्तिमे चुरादिगणे धातवः 11,100 संख्याकाः वर्तन्ते। येषु 10 गणेषु आचार्येणापि धातवः त्रिधा विभक्ताः। यथा भवन्ति पाणिनिव्याकरणे परस्मैपदिनः धातवः तत्कृते तेन अतङ्गानाः इति व्यवहारः कृतः। आत्मनेपदिनः धातवः तेषां कृते तङ्गानिनः इति व्यवहारः कृतः। ततः परम् उभयपदीनां धातूनां कृते विभाषिताः इति व्यवहारः तत्र दृश्यते। चान्द्रधातुपाठे धातवः अन्त्यवर्णक्रमेण निर्दिष्टाः। परं नैकेषु स्थलेषु प्रक्रमभङ्गोऽपि दृश्यते। इदम् अपि अत्र उल्लेखनीयं यत् सति अपि लौकिके व्याकरणे अत्र छान्दसः धातवः अपि पठिताः। यथा दीधीन् दीप्तौ वेविङ् गतौ इत्यादीनि। ततः परम् उणादिपाठविषये तत्र सर्वाणि नामानि आख्यातजानि इति सिद्धान्तः प्रसिद्धः वर्तते। शाकटायनमतम् इदं वैयाकरणनिकाये प्रसिद्धं वर्तते। एतन् मतपरिपोषणाय एव
कृद्भ्यः भिन्नाः कृत्सदृशाः उणादयः प्रत्ययाः प्रकल्पिताः। पाणिनीयशास्त्रेऽपि पंचपादी दशपादी चेति द्विविधः उणादिपाठः उपलभ्यते। व्याकरणप्रणेत्रीणाम् उणादिपाठपरम्परा मनुसृत्यैव चन्द्राचार्येण अपि लोकप्रचलितशब्दान्वाख्यानपुरस्सरम् उणादिसूत्रप्रवचनं कृतं। चन्द्राचार्येण त्रिषु पादेषु उणादिपाठः प्रणीतः। तत्र तेन 90,000,000 शब्दाः अन्वाख्याताः। यथा उणादयो बहुलम् इति आचार्येण पाणिनिना उणादीनां कृते प्रमुखं सूत्रं विरचितं, तथैव चन्द्राचार्येण उणादयः इति सूत्रं तत्र कृतम्। अत्र प्रथमे पादे 95, द्वितीये पादे 19,100, तृतीये 14,100 च सूत्राणि समुपनिबद्धानि। आहत्य सम्पूर्णे उणादिसूत्रे 28,000,000 सूत्राणि वर्तन्ते। अत्र आचार्येण सोदाहरणं सूत्रस्य अर्थनिर्देशः अपि कृतः। वर्णानुक्रमेणैव शब्दाः साधिताः। प्रथमे पादे प्रथमम् उकारान्ताः, ऊकारान्ताः इत्यादयः अजन्ताः शब्दाः साधिताः। द्वितीये पादे ककारादिक्रमेण ककारान्ताः, खकारान्ताः चेत्यादयः यकारान्तं यावत् शब्दाः साधिताः। अत्र उल्लेखनीयं यद् वकारान्तानां पाठोऽपि आचार्येण बकारान्तमध्ये एव कृतः। अत्र इदम् अवधेयं यत् ककारादीनां तात्पर्यम् अकारविशिष्टककारादिभिः वर्तते। ततः परं तृतीये पादे रेफान्तात् प्रारभ्य अवशिष्टव्यञ्जनान्ताः शब्दाः साधिताः। ततः परं दीर्घस्वरविशिष्टव्यञ्जनान्ताः विशुद्धाः हलन्ताश्च शब्दाः साधिताः। अतः परं वर्तते गणपाठः। व्याकरणप्रणेत्रीणां कृते गणपाठः भवति महत्त्वपूर्णः। स्वकीये शब्दानुशासने लाघवमुत्पादितुं वैयाकरणैः ये उपायाः अवलम्ब्यन्ते तेषु गणपाठः अन्यतमः उपायः वर्तते। महता कौशलेन आचार्येण चन्द्रगोमिना गणपाठः समुपनिबद्धः। पाणिनीये व्याकरणे ये गणाः पाणिनिना न निर्दिष्टाः आचार्येण कात्यायनेन स्ववार्तिकेषु येषाम् उल्लेखः कृतः ते अपि चन्द्रगोमिना स्वकीये गणपाठे निर्दिष्टाः। यथा उषादिगणः, कर्षादिगणः, व्यासादिगणश्चेति। आचार्येण पाणिनिना कम्बोजाल्लुक् इति सूत्रितं। ततः तत्र कात्यायनेन वार्तिकमुक्तं कम्बोजादिभ्य इति वक्तव्यम्। इदं सर्वं समालोच्य चन्द्राचार्येण सूत्रितं कम्बोजादिभ्यः लुक्। अस्मिन् विषये इदम् अपि उल्लेखनीयं यत् आचार्येण नूतनगणाः अपि कल्पिताः। अस्य प्रथमो गणः वर्तते अक्षद्यूतादिगणः, तथैव अन्तिमो गणो वर्तते हिमादिगणः। गणपाठादनन्तरं परिभाषापाठः अत्यन्तमेव महत्त्वपूर्णः। व्याकरणशास्त्रे सूत्रार्थस्य सम्यक् बोधार्थं परिभाषाः अत्यन्तमेव उपकारिण्यो वर्तन्ते। परितो व्यापृतां भाषां परिभाषां प्रचक्षते अथवा अनियमे नियमकारिणी परिभाषा इत्यादीनि परिभाषालक्षणानि वैयाकरणनिकाये सुबहु प्रसिद्धानि। अस्मिन् सन्दर्भे परिभाषास्वरूपं स्फुटतरं प्रदर्शयता आचार्येण जयदेवमिश्रेण सपरिष्कारं लक्षणं प्रोक्तम्। अप्रामाण्यज्ञानानस्कन्दित साधुत्वप्रकारकबोधजनकत्वं परिभाषात्वमिति। वस्तुतः एतासां परिभाषाणां प्रयोगेण सूत्रार्थविचालः सर्वथा निरस्यते। अत्र इदमुल्लेखनीयं यत् काश्चन परिभाषाः तु आचार्येण सूत्रत्वेन सूत्रपाठ एव सङ्कलिताः, परम् अत्र ततः अन्यासाम् उपयोगिनीनां परिभाषाणां सङ्ग्रहः परिभाषापाठे कृतः। चन्द्राचार्येण स्वपरिभाषासु अपि अल्पाक्षरतामूलकस्य लाघवस्य परिपालनं कृतं। तस्मात् तदीये परिभाषापाठेऽपि अनुवृत्तिसौकर्यार्थं परिभाषाक्रमस्य विशिष्टं महत्त्वं वर्तते। यथा अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति वर्तते प्रथमा परिभाषा। द्वितीया परिभाषा लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव। इत्थमेव ग्रहणमिति पदं षष्ठीं परिभाषां यावत् अनुवर्तते।
सूत्रशैल्यामेव परिभाषा अपि प्रदर्शितास्तस्मात् पाणिनितन्त्रे बहुपदाः याः परिभाषास् तेषां न्यूनपदीकरणम् अपि इह बहुत्र दृश्यते। अपि च अत्र कासुचित् परिभाषासु व्याकरणसिद्धान्तः अपि अनुस्यूतः वर्तन्ते। चान्द्रपरिभाषापाठे 86 संख्याकाः परिभाषाः वर्तन्ते। अत्र इदम् उल्लेखनीयं यत् अन्तिमा परिभाषा वर्तते स्वरविधौ व्यञ्जनमविद्यमानवत्। इयं परिभाषा चान्द्रव्याकरणे स्वरप्रकरणस्य संभावना विषये प्रमाणत्वेन उद्ध्रियते च। लिङ्गानुशासनमपि भवति अपरः खिलपाठः। व्याकरणशास्त्रीयेषु पाठेषु अन्यतमो अयं भवति पाठः। चन्द्राचार्येण लिङ्गानुशासनमपि प्रणीतं, परं तत् सम्प्रति नोपलभ्यते। अत्र हैमलिङ्गानुशासनस्य विवरणटीकायां सर्वानन्दप्रणीते अमरटीका सर्वस्वे च इत्यादिषु ग्रन्थेषु तत्प्रणीतलिङ्गानुशासनस्य उद्धरणानि उपलभ्यन्ते। युधिष्ठिरमीमांसकमतानुसारेण ग्रन्थोऽयं छन्दोबद्ध आसीत्। इदम् अत्र अवधेयं यत् चन्द्राचार्येण पाणिनिप्रभृतिभिः पूर्वाचार्यैः प्रणीतानि शब्दानुशासनानि सम्यक्तया परिशीलितानि। इदमपि पूर्वम् उल्लिखितं यत् तेन काश्मीराधिपतेः अभिमन्योः आज्ञाम् अनुसृत्य पातञ्जलमहाभाष्यस्य प्रचारः पुनरुद्धारश्च कृतः। तदीये व्याकरणे सविशेषं पाणिनिव्याकरणस्य प्रभावः पदे पदे परिलक्ष्यते। महाभाष्यकारस्य परामर्शः अपि तेन अनेकेषु स्थलेषु परिपालिताः। येषां सूत्राणां महाभाष्यकारेण प्रत्याख्यानं कृतं प्रायशस्तानि तेनापि स्वकीये व्याकरणे न सङ्गृहीतानि। पाणिनिव्याकरणस्य सम्यक् अध्ययनस्य अयमपि प्रभावः चन्द्राचार्यस्य सूत्रेषु वर्तते यत् वार्तिकानाम् अन्तर्भावः कौशलेन अत्र कृतः। यथा तव्यत्तव्यानीयरः वर्तते पाणिनीयं सूत्रं, तत्र वार्तिकं वर्तते केलिमर उपसङ्ख्यानं। तर्हि वार्तिकं भिन्नं सूत्रं भिन्नं, परं तत्र आचार्येण तव्यानीयर केलिमरः इत्येकस्मिन् सूत्रे एव वार्तिकस्यापि अत्र समावेशः कृतः। स्वकीये व्याकरणे मात्रादिलाघवम् उत्पादयितुम् आचार्येण महाभाष्यकारस्य पतञ्जलेः परामर्शः अपि अङ्गीकृताः। यथा अकः सवर्णे दीर्घः इति पाणिनीयस्य सूत्रस्य स्थाने पतञ्जलिपरामर्शमनुसृत्य अकोकि दीर्घः इति पाठपुरस्सरं संशोधितं। तस्य शैलीविषये वक्तुं शक्यते अनेकेषु स्थलेषु पाणिनिसूत्रापेक्षया लघुसूत्राणि अपि तेन निर्मितानि। यथा तस्मिन्निति निर्दिष्टे पूर्वस्य इति वर्तते पाणिनिसूत्रं, तस्य स्थाने सप्तम्यां पूर्वस्य। तथैव तस्मादित्युत्तरस्य इति सूत्रस्य स्थाने पञ्चम्यां पूर्वस्य इति सूत्रम् आचार्येण चन्द्रेण पठितं। तथैव विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ् इति सूत्रं पाणिनीयं वर्तते, तत्स्थाने विधिसम्प्रश्नप्रार्थनेषु इति सूत्रमेव असौ पपाठ। अनेकेषां सूत्राणां स्थाने तेन केषुचित् स्थलेषु एकमेव सूत्रम् उपन्यस्तं। स्वकीये शास्त्रे लाघवम् उत्पादयितुम् आचार्येण अनेके उपायाः अवलम्बिताः। यथा विकल्पसूचनायां प्रायः वा इति शब्दः प्रयुक्तः, तस्मादेव चन्द्राचार्येण पूर्वाचार्याणां काश्यपगार्ग्यगालवादीनाम् आचार्याणाम् उल्लेखः अत्र न कृतः। लाघवम् उत्पादयितुं लघुपर्यायवाचिनां शब्दानां प्रयोगः तेन कृतः। यथा शरीरावयवाद्यत् इति वर्तते पाणिनीयं सूत्रं, तत्स्थाने देहांशाद्यत् इति तेन सूत्रितम्। इतो मनुष्यजातेः इति पाणिनीयसूत्रस्य स्थाने तेन इतो नृजातेः इति सूत्रं तेन प्रस्तुतं। वस्तुतः तेन लाघवम् उत्पादयितुम् अनेके उपायाः अत्र अवलम्बिताः। तत्र उच्यते चन्द्रोपज्ञम् असंज्ञकं व्याकरणम् इति चान्द्रव्याकरणविषये प्रसिद्धम्। यद्यपि सर्वथा संज्ञारहितं व्याकरणं शास्त्रं नैव भवितुमर्हति, तथापि संज्ञासूत्राणां प्रायशु निरासात् कृत्रिमसंज्ञानां च स्वकीयव्याकरणात् बहिष्करणात् इयम् उक्तिः विद्वत्सु प्रसिद्धिं गता। कृत्रिमान् पारिभाषिकशब्दान् अपाकृत्य तत्स्थाने अन्वर्थसंज्ञानां प्रयोगेण एकतः स्वकीये शब्दानुशासने आचार्येण विस्पष्टतायाः सञ्चारः कृतः,
अन्यतः तादृशप्रयोगैः व्याकरणे वैज्ञानिकता, सरलता, लाघवं च इत्यादयः नानागुणाः अपि समागताः। उदाहरणत्वेन तत्र पाणिनीयसम्प्रदाये गुणः इति शब्दः प्रयुज्यते, तत्स्थाने तेन अदेङ् इति शब्दः प्रयुक्तः। वृद्धिः इत्यस्य स्थाने आदैच्, सम्प्रसारणम् इत्यस्य स्थाने यणः इकः, कर्म इत्यस्य स्थाने आप्यं व्याप्यं वा, आत्मनेपदम् इत्यस्य स्थाने तङ् तङानौ वा, परस्मैपदम् अतङानः अतङ् वा, आत्मनेपदी धातुः तङानी, परस्मैपदी धातुः अतङानः, उभयपदी विभाषितः, उपसर्गः प्रादिः, सर्वनाम्नः स्थाने सर्वादेः प्रयोगः कृतः, तद्धितः अणादिः उक्तः, बहुव्रीहेः स्थाने अन्यार्थ इति शब्दः प्रयुक्तः, द्विगुः इत्यस्य स्थाने संख्यादिः शब्दः व्यवहृतः, द्वन्द्वः इत्यस्य स्थाने चार्थः इति प्रयुक्तः, उपधा इत्यस्य स्थाने उपान्तः, टी संज्ञायाः स्थाने अन्त्याजादि इत्यादयः तेन अन्वर्थाः पारिभाषिकाः शब्दाः तत्र प्रयुक्ताः। आचार्येण चन्द्रेण स्वकीयशब्दानुशासने पाणिनेः पूर्वत्रासिद्धीया शैली अपि अङ्गीकृता। तेन स्वकीयशब्दानुशासने षष्ठाध्याये तृतीये पादे सप्तविंशं सूत्रं पूर्वत्रासिद्धमिति प्रोक्तं। तथैव असिद्धवदत्राभात् इत्यनेन पाणिनीयव्याकरणे समानाश्रये कार्ये कर्तव्ये असिद्धायाः शैली अपि तेन अनुकृता। तथा हि प्राग्युवोः अवुग्युग् असिद्धं समानाश्रये यत् विवरणम् अस्माभिः अत्र उपनिबद्धं तेन स्पष्टं भवति यत् आचार्येण चन्द्रभूमिना प्रामुख्येन पाणिनिव्याकरणस्य अन्येषां च पूर्ववर्तीनां व्याकरणानां प्रभूतम् अध्ययनं विधाय महता श्रमेण तत्सामग्र्याः पर्याप्तः उपयोगः कृतः, स्थापिता नूतनव्याकरणपरम्परा, व्याकरणप्रणयने तदीया मौलिकता तथापि स्पष्टतया दृग्गोचरी भवति, येन तदीयम् इदं व्याकरणं सरलं स्पष्टं सारवच्च जातं। तदीयायाः विलक्षणायाः प्रतिभायाः चरमोत्कर्ष एव इदं विशिष्टं शब्दानुशासनं विद्यते। अत्र इदं वक्तुं शक्यते यत् ये विविधाः पाणिन्युत्तरवर्तिनः व्याकरणसम्प्रदायाः वर्तन्ते तेषु चान्द्रव्याकरणस्य वर्तते कश्चन विलक्षणः प्रभावः। तदीयः प्रभावः आधुनिककालं यावत् बङ्गप्रदेशेऽपि दृष्टः। तेन स्वकीयव्याकरणप्रणयने महाभाष्यस्य पर्याप्तः प्रयोगः कृतः। महाभाष्ये ये परामर्शाः आसन् तेषां तेन प्रयोगः कृतः। अपि च वक्तुं शक्यते यत् विलक्षणमिदं व्याकरणम् आचार्यचन्द्रभूमिना प्रणीतं। वस्तुतः अद्य यः पाठः अस्माभिः प्रस्तुतः तत्र केचन बिन्दवः अनेकेषु व्याकरणसम्प्रदायेषु चान्द्रव्याकरणस्य महत्त्वं, ततः आचार्यचन्द्रभूमिनः अस्माभिः परिचयः प्रस्तुतः, तद्विषये तस्य जन्मस्थानवंशादिविषये मूलनिवासविषये इदं स्पष्टं भवति यत् यद्यपि पर्याप्तानि स्रोतांसि न विद्यन्ते तथापि कैश्चित् स्रोतोभिः केचन निष्कर्षाः अत्र अस्माभिः प्रस्तुताः। ततः परं कृतित्वविषये तेन व्याकरणविषयिण्यः याः रचनाः कृताः तेषामपि अस्माभिः उल्लेखः कृतः। तदितरे ग्रन्थाः अपि तेन प्रणीताः, तेषामपि अस्माभिः उल्लेखः कृतः। चान्द्रव्याकरणस्य स्वरूपविषये चर्चाप्रसङ्गे अस्माभिः चर्चितं यत् यद्यपि केचन विद्वांसः मन्यन्ते यत् अष्टाध्यायात्मकम् आसीत् चान्द्रव्याकरणं, तथापि अद्यत्वे षडध्यायात्मकम् इदं व्याकरणं वर्तते। तत्र केषु केषु अध्यायेषु कः कः विषयः सङ्गृहीतः तस्यापि अस्माभिः उल्लेखः कृतः। चान्द्रव्याकरणस्य सामग्र्याः क्रमबद्धं विवेचनम् अस्माभिः प्रस्तुतं। चान्द्रव्याकरणस्य ये खिलपाठाः भवन्ति, धातुपाठः, उणादिपाठः, गणपाठः, परिभाषापाठः, लिङ्गानुशासनं, तेषामपि अस्माभिः चर्चा अत्र प्रस्तुता। चान्द्रव्याकरणस्य या शैली वर्तते तद्विषयेपि अस्माभिः चर्चितं। पाणिनिव्याकरणेन सह तस्याः शैल्याः किं साम्यं किं वैषम्यम् इत्यपि
समासेन अस्माभिः अत्र चर्चितम्। अन्ते च अस्य व्याकरणस्य वैलक्षण्यम् अस्माभिः अत्र प्रतिपादितम्। सर्वेभ्यः नमो नमः।